नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् षष्टितमः सर्गः। रामोन्मादः। वृषमाव्रजमानस्य तस्यादो वामलोचनं प्रास्फुरच्चास्कलद्रामः वेपतुच्चाप्यजायत उपालक्ष्य निमित्तानि सोऽशुभानि मुहुर्मुहुः अभिक्षेमं तु सीताया इति वै व्याजहार च त्वरमानो जगामात सीतादर्शनलालसः शून्यमावसतं दृष्ट्वा बभूवोद्विग्नमानसः उद्भ्रमन्निव वेगेन विक्षिपन् रघुनन्दनः तत्र तत्रोडजस्थानम् अभिवीक्ष्य समन्ततः ददर्श पर्णशालां च रहितां सीतया तदा श्रिया विरहितां ध्वस्तां हेमन्ते पद्मिनीमिव रुदन्तमिव वृक्षैश्च म्लानपुष्पमृगद्विजं श्रिया विहीनं विध्वस्तं संत्यक्तवनदेवतं विप्रकीर्णाजिनकुशं विप्रविद्धवृषीकटं दृष्ट्वा शून्योटजस्थानं विललाप पुनः पुनः। हृतामृता वा नष्टा वा भक्षिता वा भविष्यति निलीनाप्यथवा भीरुः अथवा वनमाश्रिता गता विचेतुं पुष्पाणि फलान्यपि च वा पुनः अथवा पद्मिनीं याता जलार्तं वा नदीं गदां यत्नान् मृगयमानस्तु नाससादवने प्रियां शोकरक्ते क्षणशोकाद् उन्मत्त इव लक्ष्यते वृक्षाद् वृक्षं प्रधावान् सः गिरेच्छाद्रिं नदान् नदीं बभूव विलपन् रामः शोकपङ्कार्णवाप्लुतः अपि कच्चित् त्वया दृष्टा सा कदम्ब प्रिया प्रिया कदम्बयति जानीषे शंससीतां शुभाननां स्निग्धपल्लवसङ्काशा पीतकौशेयवासिनी शंसस्व यदि वा दृष्टा बिल्वोपमस्तनी अथवार्जुनशंसत्वं प्रियां तामर्जुनप्रियां जनकस्य सुताभिरुः यदि जीवति वा न वां ककुभक्ककुभोरुं तां व्यक्तं जानाति मैथिलीं यथा पल्लवपुष्पाढ्यः बाधिह्येष वनस्पतिः भ्रमरैरुपगीतश्च यथा द्रुमवरोह्ययम् एष व्यक्तं विजानाति तिलकस्तिलकप्रियाम् अशोकशोकापनुतं शोकोपहतचेतसं त्वन्नामानं कुरु क्षिप्रं प्रिया सन्दर्शनेन मां यदि तालत्वया दृष्टां पक्वतालफलस्तनि कथयस्व वरारोहां कारुण्यं यदि ते मयि यदि दृष्टा त्वया सीता जम्बुजाम्बूनदप्रभां प्रियां यदि विजानीषे निःशङ्कं कथयस्व मे अहो त्वं कर्णिकाराध्य सुपुष्पै शोभसे भृशं कर्णिकारप्रिया साध्वी शंसदृष्टा प्रिया यदि शूतनीपमहासालान् पनसान् कुरवान् दवान् ताडिमानसनान् गत्वा दृष्ट्वा रामो महायशाः बगुलानत पुन्नागान् चम्पकान् केतकीस्तथा पृच्छन् रामो वने भ्रान्तः उन्मत्त इव लक्ष्यते अथवा मृगशाभाक्षीं मृगजानासि मैथिलीं मृगविप्रेक्षणीकान्ता मृगीभिः सहिता भवेन् गजसा गजनासोरुः यदि दृष्टा त्वया भवेन् तां मन्ये विदितां तुभ्यम् आख्याहि वरवारण शार्दूल यदि सा दृष्टा प्रिया चन्द्रनिबानना मैथिली मम विस्रब्धं
कथयस्व न ते भयं किं धावसि प्रिये दूरं दृष्टासि कमले क्षणे वृक्षैराच्छाद्य चात्मानं किं मां न प्रतिभाषसे तिष्ठ तिष्ठ वरारोहे न तेऽस्ति करुणामयि नात्यर्थं हास्यशीलासि किमर्थं मामुपेक्षसे पीदकौशेयकेनासि शुचिता वरवर्णिनि धावन्त्यपि मया दृष्टा तिष्ठ यद्यस्ति सौहृदं नैव सा नूनमथवा हिंसिता चारुहासिनि कृच्छ्रं प्राप्तं हि मां नूनं यतोपेक्षितुमर्हति व्यक्तं सा भक्षिता बाला राक्षसैः पिशिता शनैः विभज्याङ्गानि सर्वाणि मया विरहिता प्रिया नूनं तच्चुपदन्तोष्टं सुनासं चारुकुण्डलं पूर्णचन्द्रनिभं ग्रस्तं मुखं निष्प्रभतां गतं सा हि चम्पकवर्णाभा ग्रीवाग्रैवेयशोभिता कोमला विलपन्त्यास्तु कान्ताया भक्षिता शुभा नूनं विक्षिप्यमानौ तौ बाहुपल्लवकोमलं भक्षितौ वेपमानाग्रं सहस्ताभरणां गतं मया विरहिता बाला रक्षसा भक्षणाय वै सार्तेनेव परित्यक्ता भक्षिता बहुबान्धवां हा लक्ष्मण महाबाहो पश्यसि त्वं प्रियां क्वचिन् हा प्रिये क्व गदा भद्रे हा सीतेति पुनः पुनः इत्येवं विलपन् रामः परिधावन् वनाद्वनं क्वचिद् उद्भ्रमते वेगात् क्वचिद् विभ्रमते बलाद् क्वचिन्मन्त इवापादि कान्तान्वेषण तत्परः स वनानि नदीशैलान् गिरिप्रस्रवणानि च काननानि च वेगेन भ्रमत्य परिसंस्थितः तथा स गत्वा विपुलं महद्वनं परीत्य सर्वं त्वतमैथिलीं प्रति अनिष्टिताशः स चकार मार्गणे पुनः प्रियाया परमं परिश्रमम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे रामोन्मातो नाम षष्टितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।